श्रीगणेशाय नमः। अथ श्रीराधा कृपाकटाक्ष स्तोत्र। मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणी प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी व्रजेन्द्रभानुनन्दिनी व्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालबालपल्लव प्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गलो प्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससम्भ्रमं दृगन्तबाणपातनैः निरन्तरं वशीकृत प्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पक प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरशाबलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशेषहावभावधीर हीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भकुम्भशोस्तनी प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मृणालवालवल्लरी तरङ्गरङ्गदुर्लते लताग्रलास्यलोलनीललोचनावलोकने ललल्लुलुन्मलन्मनोज्ञमुग्धमोहनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् सुवर्णमालिकाञ्चित त्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गलीगुण त्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तल प्रसूनगुच्छगुम्भिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंशनिक्कणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते
हिमाद्रिजा पुलोमजा विरिञ्चजावरप्रदे अपार सिद्धिरिद्धिदिग्धसम्पदङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी व्रजेश्वरी व्रजाधिपे श्रीराधिके नमोऽस्तुते अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपाकटाक्षभाजनम् भवेत् तदैव सञ्चित त्रिरूपकर्मनाशकम् भवेत् तदा व्रजेन्द्रसूनुमण्डल प्रवेशनम् राकायाञ्च शीताष्टम्यां दशम्याञ्च विशुद्धधिः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तन्तमाप्नोति साधकः राधाकृपाकटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिं च तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यति राधिकाम् तेन सा तत्क्षणादेव तुष्टा दत्ते महावरम् येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरम् नित्यलीला प्रवेशञ्च ददाति श्रीव्रजाधिपः अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणी प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी व्रजेन्द्रभानुनन्दिनी व्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालबालपल्लव प्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गल प्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससम्भ्रमं दृगन्तबाणपातनैः निरन्तरं वशीकृत प्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पक प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरशाबलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम्
अशेष हाव भाव धीर हीर हार भूषिते प्रभूत सात कुंभ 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 सुस्तनी प्रशस्त मंद हास्य चूर्ण पूर्ण सौख्य सागरे कदा करिष्यसि मां कृपा कटाक्ष भाजनम् मृणाल वाल वल्लरी तरंग रंग दुर्लते लताग्रलास्य लोल नील लोचनावलोकने ललल्लुलुन्मलन् मनोज्ञ मुग्ध मोहनाश्रिते कदा करिष्यसि मां कृपा कटाक्ष भाजनम् सुवर्णमालिकाञ्चित त्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गलीगुण त्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तल प्रसूनगुच्छगुम्भिते कदा करिष्यसि मां कृपा कटाक्ष भाजनम् नितम्बबिम्बलम्बमान पुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपा कटाक्ष भाजनम् अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंश निक्कणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपा कटाक्ष भाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजापुलोमजा विरिञ्च जावरप्रदे अपार सिद्धिरिद्धिदिग्धसम्पदङ्गुलीनखे कदा करिष्यसि मां कृपा कटाक्ष भाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेद भारतीश्वरी प्रमाण शासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोद काननेश्वरी व्रजेश्वरी व्रजाधिपे श्रीराधिके नमोस्तुते अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपा कटाक्ष भाजनम् भवेत् तदैव सञ्चित त्रिरूपकर्मनाशकम् भवेत् तदा व्रजेन्द्रसूनुमण्डल प्रवेशनम् राकायाञ्च शीताष्टम्यां दशम्याञ्च विशुद्धधिः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तन्तमाप्नोति साधकः राधाकृपा कटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिं च तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यति राधिकाम् तेन सा तत्क्षणादेव तुष्टा दत्ते महावरम् येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरम् नित्यलीलाप्रवेशं च
ददाति श्रीव्रजाधिपः। अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते। मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणी प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी व्रजेन्द्रभानुनन्दिनी व्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालबालपल्लव प्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गलो प्रसङ्गभङ्गुरभ्रुवाम् सविभ्रमं ससम्भ्रमं दृगन्तबाणपातनैः निरन्तरं वशीकृत प्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पक प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरशाबलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशेषहावभावधीर हीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भकुम्भशोस्तनी प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मृणालवालवल्लरी तरङ्गरङ्गदुर्लते लताग्रलास्यलोलनीललोचनावलोकने ललल्लुलुन्मलन्मनोज्ञमुग्धमोहनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् सुवर्णमालिकाञ्चितत्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गलीगुण त्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तल प्रसूनगुच्छगुम्भिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंशनिक्कणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते
हिमाद्रिजा पुलोमजा विरिञ्च जावरप्रदे अपार सिद्धिरिद्धिदिग्धसम्पदङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी व्रजेश्वरी व्रजाधिपे श्रीराधिके नमोऽस्तुते अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपाकटाक्षभाजनम् भवेत् तदैव सञ्चित त्रिरूपकर्मनाशकम् भवेत् तदा व्रजेन्द्रसूनुमण्डल प्रवेशनम् राकायाञ्च शीताष्टम्यां दशम्यां च विशुद्धधिः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तन्तमाप्नोति साधकः राधाकृपाकटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिं च तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यति राधिकाम् तेन सा तत्क्षणादेव तुष्टा दत्ते महावरम् येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरम् नित्यलीलाप्रवेशं च ददाति श्रीव्रजाधिपः अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणी प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी व्रजेन्द्रभानुनन्दिनी व्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालबालपल्लव प्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गल प्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससम्भ्रमं दृगन्तबाणपातनैः निरन्तरं वशीकृत प्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पक प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरशाबलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम्
अशेष हाव भाव धीर हीर हार भूषिते प्रभूत सात कुंभ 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 शोस्तनी प्रशस्त मंद हास्य चूर्ण पूर्ण सौख्य सागरे कदा करिष्यसि मां कृपा कटाक्ष भाजनम् मृणाल वाल वल्लरी तरंग रंग दुर्लते लताग्रलास्य लोल नील लोचनावलोकने ललल्लुलुन्मलन्मनोज्ञ मुग्ध मोहनाश्रिते कदा करिष्यसि मां कृपा कटाक्ष भाजनम् सुवर्णमालिकाञ्चित त्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गली गुण त्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तल प्रसूनगुच्छगुम्भिते कदा करिष्यसि मां कृपा कटाक्ष भाजनम् नितम्बबिम्बलम्बमान पुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपा कटाक्ष भाजनम् अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंश निक्कणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपा कटाक्ष भाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजा पुलोमजा विरिञ्च जावरप्रदे अपार सिद्धिरिद्धिदिग्धसम्पदङ्गुलीनखे कदा करिष्यसि मां कृपा कटाक्ष भाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेद भारतीश्वरी प्रमाण शासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोद काननेश्वरी व्रजेश्वरी व्रजाधिपे श्रीराधिके नमोस्तुते अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपा कटाक्ष भाजनम् भवेत् तदैव सञ्चित त्रिरूपकर्मनाशकम् भवेत् तदा व्रजेन्द्रसूनुमण्डल प्रवेशनम् राकायाञ्च शीताष्टम्यां दशम्याञ्च विशुद्धधिः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तन्तमाप्नोति साधकः राधाकृपा कटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिं च तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यति राधिकाम् तेन सा तत्क्षणादेव तुष्टा दत्ते महावरम् येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरम् नित्यलीलाप्रवेशं च
ददाति श्रीव्रजाधिपः। अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते। मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणी प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी व्रजेन्द्रभानुनन्दिनी व्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालबालपल्लव प्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गलो प्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससम्भ्रमं दृगन्तबाणपातनैः निरन्तरं वशीकृत प्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पक प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरशाबलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशेषहावभावधीर हीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भकुम्भशोस्तनी प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मृणालवालवल्लरी तरङ्गरङ्गदुर्लते लताग्रलास्यलोलनीललोचनावलोकने ललल्लुलुन्मलन्मनोज्ञमुग्धमोहनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् सुवर्णमालिकाञ्चित त्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गलीगुण त्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तल प्रसूनगुच्छगुम्भिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंशनिक्कणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते
हिमाद्रिजा पुलोमजा विरिञ्च जावरप्रदे अपार सिद्धिरिद्धिदिग्धसम्पदङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी व्रजेश्वरी व्रजाधिपे श्रीराधिके नमोऽस्तुते अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपाकटाक्षभाजनम् भवेत्तदैव सञ्चित त्रिरूपकर्मनाशकम् भवेत्तदा व्रजेन्द्रसूनुमण्डल प्रवेशनम् राकायाञ्च सिताष्टम्यां दशम्याञ्च विशुद्धधिः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तन्तमाप्नोति साधकः राधाकृपाकटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिञ्च तथा लभेत् ऐश्वर्यञ्च लभेत् साक्षात् दृशा पश्यति राधिकाम् तेन सा तत्क्षणादेव तुष्टा दत्ते महावरम् येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरम् नित्यलीलाप्रवेशञ्च ददाति श्रीव्रजाधिपः अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणी प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी व्रजेन्द्रभानुनन्दिनी व्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालबालपल्लव प्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गल प्रसङ्गभङ्गुरभ्रुवाम् सविभ्रमं ससम्भ्रमं दृगन्तबाणपातनैः निरन्तरं वशीकृत प्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पक प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरशाबलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम्
अशेष हाव भावधीर हीर हार भूषिते प्रभूत सात कुंभ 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 सुस्तनी प्रशस्त मंद हास्य चूर्ण पूर्ण सौख्य सागरे कदा करिष्यसि मां कृपा कटाक्ष भाजनम् मृणाल वाल वल्लरी तरंग रंग दुर्लते लताग्रलास्य लोल नील लोचनावलोकने ललल्लुलुन्मलन् मनोज्ञ मुग्ध मोहनाश्रिते कदा करिष्यसि मां कृपा कटाक्ष भाजनम् सुवर्णमालिकाञ्चित त्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गलीगुण त्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तल प्रसूनगुच्छगुम्भिते कदा करिष्यसि मां कृपा कटाक्ष भाजनम् नितम्बबिम्बलम्बमान पुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपा कटाक्ष भाजनम् अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंशनिक्कणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपा कटाक्ष भाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजापुलोमजा विरिञ्च जावरप्रदे अपारसिद्धिरिद्धिदिग्धसम्पदङ्गुलीनखे कदा करिष्यसि मां कृपा कटाक्ष भाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेद भारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी व्रजेश्वरी व्रजाधिपे श्रीराधिके नमोस्तुते अमुम्ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपा कटाक्ष भाजनम् भवेत्तदैव सञ्चित त्रिरूपकर्मनाशकम् भवेत्तदा व्रजेन्द्रसूनुमण्डल प्रवेशनम् राकायाञ्च सिताष्टम्यां दशम्याञ्च विशुद्धधिः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तन्तमाप्नोति साधकः राधाकृपा कटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिं च तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यति राधिकाम् तेन सा तत्क्षणादेव तुष्टा दत्ते महावरम् येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरम् नित्यलीलाप्रवेशं च
ददाति श्रीव्रजाधिपः। अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते। मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनि व्रजेन्द्रभानुनन्दिनि व्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालबालपल्लव प्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गलो प्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससम्भ्रमं दृगन्तबाणपातनैः निरन्तरं वशीकृत प्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पक प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरशाबलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशेषहावभावधीर हीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भकुम्भशोस्तनि प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मृणालवालवल्लरी तरङ्गरङ्गदुर्लते लताग्रलास्यलोलनीललोचनावलोकने ललल्लुलुन्मलन्मनोज्ञमुग्धमोहनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् सुवर्णमालिकाञ्चित त्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गलीगुण त्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तल प्रसूनगुच्छगुम्भिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंशनिक्कणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते
हिमाद्रिजा पुलोमजा विरिञ्च जावरप्रदे अपार सिद्धिरिद्धि दिग्ध सम्पदङ्गुलीनखे कदा करिष्यसि मां कृपा कटाक्ष भाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेद भारतीश्वरी प्रमाण शासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोद काननेश्वरी व्रजेश्वरी व्रजाधिपे श्रीराधिके नमोस्तुते अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपाकटाक्षभाजनम् भवेत् तदैव सञ्चित त्रिरूपकर्मनाशकम् भवेत् तदा व्रजेन्द्रसूनुमण्डल प्रवेशनम् राकायाञ्च सिताष्टम्यां दशम्याञ्च विशुद्धधिः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तन्तमाप्नोति साधकः राधाकृपाकटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिञ्च तथा लभेत् ऐश्वर्यञ्च लभेत् साक्षात् दृशा पश्यति राधिकाम् तेन सा तत्क्षणादेव तुष्टा दत्ते महावरम् येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरम् नित्यलीलाप्रवेशञ्च ददाति श्रीव्रजाधिपः अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणी प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी व्रजेन्द्रभानुनन्दिनी व्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालबालपल्लव प्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गल प्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससम्भ्रमं दृगन्तबाणपातनैः निरन्तरं वशीकृत प्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पक प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरशाबलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम्
अशेष हाव भाव धीर हीर हार भूषिते प्रभूत सात कुंभ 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 सुस्तनी प्रशस्त मंद हास्य चूर्ण पूर्ण सौख्य सागरे कदा करिष्यसि मां कृपा कटाक्ष भाजनम् मृणाल वाल वल्लरी तरंग रंग दुर्लते लताग्रलास्य लोल नील लोचनावलोकने ललल्लुलुन्मलन मनोज्ञ मुग्ध मोहनाश्रिते कदा करिष्यसि मां कृपा कटाक्ष भाजनम् सुवर्णमालिकाञ्चित त्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गली गुण त्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तल प्रसूनगुच्छगुम्भिते कदा करिष्यसि मां कृपा कटाक्ष भाजनम् नितम्बबिम्बलम्बमान पुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डकावराह सौभगोरुके कदा करिष्यसि मां कृपा कटाक्ष भाजनम् अनेकमन्त्रनाद मञ्जुनूपुरारवस्खलत् समाजराजहंस वंश निक्कणाति गौरवे विलोलहेम वल्लरी विडम्ब चारुचक्रमे कदा करिष्यसि मां कृपा कटाक्ष भाजनम् अनन्तकोटि विष्णुलोकनम्र पद्मजार्चिते हिमाद्रिजा पुलोमजा विरिञ्च जावरप्रदे अपार सिद्धिरिद्धि दिग्ध सम्पदङ्गुलीनखे कदा करिष्यसि मां कृपा कटाक्ष भाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेद भारतीश्वरी प्रमाण शासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोद काननेश्वरी व्रजेश्वरी व्रजाधिपे श्रीराधिके नमोस्तुते अमुम्ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपा कटाक्ष भाजनम् भवेत् तदैव सञ्चित त्रिरूपकर्मनाशकम् भवेत् तदा व्रजेन्द्रसूनुमण्डल प्रवेशनम् राकायाञ्च सिताष्टम्यां दशम्यां च विशुद्धधिः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तन्तमाप्नोति साधकः राधाकृपा कटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिं च तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यति राधिकाम् तेन सा तत्क्षणादेव तुष्टा दत्ते महावरम् येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरम् नित्यलीलाप्रवेशं च
ददाति श्रीव्रजाधिपः। अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते। मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणी प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी व्रजेन्द्रभानुनन्दिनी व्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालबालपल्लव प्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गलो प्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससम्भ्रमं दृगन्तबाणपातनैः निरन्तरं वशीकृत प्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पक प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरशाबलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशेषहावभावधीर हीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भकुम्भशोस्तनी प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मृणालवालवल्लरी तरङ्गरङ्गदोर्लते लताग्रलास्यलोलनीललोचनावलोकने ललल्लुलुन्मलन्मनोज्ञमुग्धमोहनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् सुवर्णमालिकाञ्चित त्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गलीगुण त्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तल प्रसूनगुच्छगुम्भिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंशनिक्कणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते
हिमाद्रिजा पुलोमजा विरिञ्च जावरप्रदे अपार सिद्धिरिद्धि दिग्ध सम्पदङ्गुलीनखे कदा करिष्यसि मां कृपा कटाक्ष भाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेद भारतीश्वरी प्रमाण शासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोद काननेश्वरी व्रजेश्वरी व्रजाधिपे श्रीराधिके नमोस्तुते अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपाकटाक्ष भाजनम् भवेत् तदैव सञ्चित त्रिरूपकर्मनाशकम् भवेत् तदा व्रजेन्द्रसूनुमण्डल प्रवेशनम् राकायाञ्च शीताष्टम्यां दशम्याञ्च विशुद्धधिः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तन्तमाप्नोति साधकः राधाकृपाकटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिञ्च तथा लभेत् ऐश्वर्यञ्च लभेत् साक्षात् दृशा पश्यति राधिकाम् तेन सा तत्क्षणादेव तुष्टा दत्ते महावरम् येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरम् नित्यलीला प्रवेशञ्च ददाति श्रीव्रजाधिपः अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणी प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी व्रजेन्द्रभानुनन्दिनी व्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालबालपल्लव प्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गल प्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससम्भ्रमं दृगन्तबाणपातनैः निरन्तरं वशीकृत प्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पक प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरशाबलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम्
अशेष हाव भाव धीर हीर हार भूषिते प्रभूत सात कुंभ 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 सुस्तनी प्रशस्त मंद हास्य चूर्ण पूर्ण सौख्य सागरे कदा करिष्यसि मां कृपा कटाक्ष भाजनम् मृणाल वाल वल्लरी तरंग रंग दुर्लते लताग्रलास्य लोल नील लोचनावलोकने ललल्लुलुन्मलन् मनोज्ञ मुग्ध मोहनाश्रिते कदा करिष्यसि मां कृपा कटाक्ष भाजनम् सुवर्णमालिकाञ्चित त्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गली गुण त्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तल प्रसूनगुच्छगुम्भिते कदा करिष्यसि मां कृपा कटाक्ष भाजनम् नितम्बबिम्बलम्बमान पुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपा कटाक्ष भाजनम् अनेकमन्त्रनाद मञ्जुनूपुरारवस्खलत् समाजराजहंस वंश निक्कणाति गौरवे विलोल हेम वल्लरी विडम्ब चारुचक्रमे कदा करिष्यसि मां कृपा कटाक्ष भाजनम् अनन्तकोटि विष्णुलोक नम्र पद्मजार्चिते हिमाद्रिजा पुलोमजा विरिञ्च जावरप्रदे अपार सिद्धिरिद्धि दिग्ध सम्पदङ्गुलीनखे कदा करिष्यसि मां कृपा कटाक्ष भाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेद भारतीश्वरी प्रमाण शासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोद काननेश्वरी व्रजेश्वरी व्रजाधिपे श्रीराधिके नमोस्तुते अमुम्ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपा कटाक्ष भाजनम् भवेत् तदैव सञ्चित त्रिरूपकर्मनाशकम् भवेत् तदा व्रजेन्द्रसूनुमण्डल प्रवेशनम् राकायाञ्च शीताष्टम्यां दशम्याञ्च विशुद्धधिः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तन्तमाप्नोति साधकः राधाकृपा कटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिं च तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यति राधिकाम् तेन सा तत्क्षणादेव तुष्टा दत्ते महावरम् येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरम् नित्यलीलाप्रवेशं च
ददाति श्रीव्रजाधिपः। अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते। मुनीन्द्रवृन्दवन्दिते त्रिलोकशोकहारिणी प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी व्रजेन्द्रभानुनन्दिनी व्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालबालपल्लव प्रभारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गलो प्रसङ्गभङ्गुरभ्रुवां सविभ्रमं ससम्भ्रमं दृगन्तबाणपातनैः निरन्तरं वशीकृत प्रतीतिनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पक प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटिशारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरशाबलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशेषहावभावधीर हीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भकुम्भशोस्तनी प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मृणालवालवल्लरी तरङ्गरङ्गदुर्लते लताग्रलास्यलोलनीललोचनावलोकने ललल्लुलुन्मलन्मनोज्ञमुग्धमोहनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् सुवर्णमालिकाञ्चितत्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गलीगुण त्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तल प्रसूनगुच्छगुम्भिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डकावराहसौभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जुनूपुरारवस्खलत् समाजराजहंसवंशनिक्कणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचक्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते
हिमाद्रिजा पुलोमजा विरिञ्च जावरप्रदे अपार सिद्धिरिद्धिदिग्धसम्पदङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी व्रजेश्वरी व्रजाधिपे श्रीराधिके नमोऽस्तुते अमुं ममाद्भुतं स्तवं निशम्य भानुनन्दनी करोतु सन्ततं जनं कृपाकटाक्षभाजनम् भवेत् तदैव सञ्चित त्रिरूपकर्मनाशकम् भवेत् तदा व्रजेन्द्रसूनुमण्डल प्रवेशनम् राकायाञ्च शीताष्टम्यां दशम्याञ्च विशुद्धधिः एकादश्यां त्रयोदश्यां यः पठेत् स शिवः स्वयं यं यं कामयते कामं तन्तमाप्नोति साधकः राधाकृपाकटाक्षेण भुक्त्वान्ते मोक्षमाप्नुयात् उरुदघ्ने नाभिदघ्ने हृदघ्ने कण्ठदघ्नके राधाकुण्डजले स्थित्वा यः पठेत् साधकस्तु सः तस्य सर्वार्थसिद्धिः स्यात् वाक्सिद्धिं च तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् दृशा पश्यति राधिकाम् तेन सा तत्क्षणादेव तुष्टा दत्ते महावरम् येन पश्यन्ति नेत्राभ्यां तत्प्रियं श्यामसुन्दरम् नित्यलीलाप्रवेशं च ददाति श्रीव्रजाधिपः अतः परतरं प्राप्त्यै वैष्णवस्य न विद्यते।